అథ అష్టమः सर्गः। शतस्य मध्ये भवनस्य संस्थितं महद्विमानं मणिवज्रचित्रितं पतत्वजाम्बो नरजालकृत्रिमं ददर्श वीरपवनात्मजः कपिः तदप्रमेय प्रतिकारकृत्रिमं कृतं स्वयं साध्विः विश्वकर्मणा दिवंगतं वायुपथप्रतिष्ठितं व्यराजदादित्यपथस्य लक्ष्मवते न तत्र किञ्चिन्न कृतं प्रयत्नतो न तत्र किञ्चिन्न महार्घरत्नवते न ते विशेषान् यथा सुरेष्वपि न तत्र किञ्चिन्न महाविशेषवते तपस्समाधानपराक्रमार्जितं मनस्समाधानविचारचारिणम् अनेकसंस्थानविशेषनिर्मितं ततस्तस्तुल्यविशेषदर्शनम् विशेषमालम्ब्यविशेषसंस्थितं विचित्रकूटं बहुकूटमण्डितं मनोभिरामं शरदिन्दुनिर्मलं विचित्रकूटं शिखरं गिरेर्यथा वहन्ति यं कुण्डलशोभिताननाः महाशना व्योमचरा निशाचराः विरुत्तविध्वस्तविशाललोचनाः महाजवा भूतगणाः सहस्रशः वसन्तपुष्पोत्करचारुदर्शनं वसन्तमासादपि कान्तदर्शनं सपुष्पकं तत्र विमानमुत्तमं ददर्श तद्वानरवीरसत्तमः। इत्यार्षे श्रीमद्रामायणे वाल्मीकीय आदिकाव्ये सुन्दरकाण्डे अष्टमः सर्गः।